ओम गं गणपतये नमः। श्री अय्यप्पा पंचरत्नं लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वतीहृदयानन्दं शास्तारं प्रणमाम्यहं। विप्रपूज्यं विश्ववन्द्यं विष्णुशम्भोः प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहं। मत्तमातङ्गगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवमस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पाण्ड्ये संसतिलकं केरले केलिविग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्ता वसति मानसे। श्री